नमो वेंकटेशाय ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवमुपास्महे। तिरुमल तिरुपति देवस्थान वारु मतं मनकु नालुगु वेदालु ई नालुगु वेदालु उपशाखल तोटि 1132 वेद शाखलुगा उन्नायि मन की तेलुस्तुन्नाई। दांट्लो ऋग्वेदं मोट्टमोदटिदि, रेंडु यजुर्वेदं, मूडु सामवेदं, नालुगु अथर्ववेदं। ऋग्वेदं यजुर्वेदं सामवेदं पारायणलु पूर्तयि ई रोजु नुंचि अथर्ववेदंलो शौनक शाख अनेटुवंटि शाखनि प्रारंभं चेयडं जरुगुतोंदि। मन की नालुगु वेदाल्लो कूडा चाला गोप्पवैन रहस्यालन्नी कूडा उन्नायि। अदि पेद्दल द्वारा महर्षुल द्वारा वच्चिनटुवंटि अन्नी कूडा गुरुवुल दग्गर शुश्रूष चेसि अध्ययनं चेसि गुरुसेव चेस्ते आ गुरुवु द्वारा ए मंत्रान्नि मनं ए रकंगा विनियोगिंचुकोवालो तेलुस्तुंदि। अलागे मन की ऋग्वेदंलो मन्युसूक्तमनी अलगे कृष्ण यजुर्वेद में रुद्राध्याय नमकमन चेप्तार नमक चमकालनी अलगे सामवेद में देवता स्तुति कोसम कोई गानालु अभी चेप्पबड्डायि। अलगे अथर्ववेद में मन शरीर में एर्पड़िनटुवंटि अनेक अनेक రోగాలు ఇవన్నీ కూడా నివృత్తవడం కోసమని ఇవాల మనం లోకంలో చూస్తున్నాం। కరోనా అనేటువంటి మహావ్యాధి ప్రపంచవ్యాప్తంగా అందర్నీ కూడా ఇబ్బంది పెడుతోంది। దానికి నివృత్తి మార్గం మొత్తం నాలుగు వేదాల్లోనూ కూడా ఉన్నాయి రహస్యాలు। అది దర్శించిన వాళ్ళకి తప్పకుండా దాని గురించి తెలుస్తుంది। అత్రినాత్వా క్రిమేహన్మే కణ్వే న జమదగ్నినా అని కొన్ని క్రిమిసూక్తాలని చెప్పడం జరిగింది। అలాగే చాలామంది సూర్య నమస్కారాలు చేస్తుంటారు, సూర్య సంబంధమైనటువంటిది మహాసౌరం అని, కృష్ణ యజుర్వేదంలో ఉండేటువంటి అరుణం అని, అలాగే అథర్వవేదంలో ఉండేటువంటి క్రిమినాశక సూక్తాలు క్రిమిఘ్నం ఇలాంటి సూక్తాలని పారాయణ చేస్తే ప్రపంచం అంతా కూడా సుఖశాంతులతో ఉంటుంది, అమృతమయమైనటువంటి దేహం తయారవుతుందని, మన శరీరంలోకి ఏ విధమైనటువంటి క్రిమికీటకాలని దరిచేరకుండా ఉండేటువంటి రక్షణ కవచం చేస్తుందని పెద్దలు చెప్తున్నారు। అలాగే యజ్ఞయాగాది కృతవల్లో ఏదైనా లోపాలోపాలు జరిగితే గనక ఆ లోపాలను సరిదిద్దడం కోసమని అథర్వవేదం చదువుకున్నటువంటి పండితుల్ని నియమించడం, వారు ఆ కార్యక్రమాలన్నీ కూడా వైభవంగా జరగడానికి తగిన విధంగా వీరు సహాయ సంపత్తులు అందజేయడం అనేది అనూచరంగా వస్తుంది। ఈ వేదంలో అనంతంగా అనేకమైనటువంటి రహస్యాలన్నీ కూడా దాగి ఉన్నాయి। వాటిని రోజు ఆ మంత్రాలు విన్నా, ఎవరైనా చదువుతుంటే విన్నా, ఎక్కడైనా పారాయణ జరుగుతున్నప్పుడు చూసినా, లేకపోతే పరమాత్మకి ఈ వేద పారాయణ చేసి అర్పించడం వల్ల మనకి సకల శ్రేయస్సులు కలుగుతాయి। దీంట్లో ఏ విధమైనటువంటి సంశయం లేదు। ఈ రోజు నుంచి అథర్వవేదంలో శౌనక శాఖ అనేటువంటి శాఖని పారాయణ చేయడం జరుగుతోంది। శ్రీ గురుభ్యో నమః హరిః ఓం। గురు బ్రహ్మా గురు విష్ణు గురు దేవో మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః। గణనాథ సరస్వతి రవి శుక్ర బృహస్పతి పంచేదాని స్మరే నిత్యం వేదవాణీ ప్రవర్తతే।
पूर्णं शास्त्रकल्लोलसंकुलं विष्णु भक्त महाफेनं वंदेहं शौनकार्णवम् शनो देवी अभिष्टाय आपो भवन्तु पीतये शय्योरभिस्रावन्तु नः ये त्रिसप्ताः पारयन्ति विश्वारूपाणि बिभ्रातः वाचस्पतिर्बला तेषां तन्वो अद्यदाधातु मे पुनरेहि वाचस्पते देवे नमनासा सह वसोऽष्पदे निरामयमय्येवास्तु मयि श्रुतम् इहैवाभिविता नोभे आर्त्री वर्ज्यया वाचस्पतिर्नियच्छतु मय्येवास्तु मयि श्रुतम् उपाहूतो वाचस्पतिरुपास्मान् वाचस्पतिर्ह्वयताम् संश्रुतेनागमे महिमा श्रुतेन विराधिषि विद्मा शरस्यापि धर्मम् पर्जन्यम् भूरिधायसम् विद्मोऽश्वस्य मातरम् पृथिवीर्भूरिवत्पसम् ज्याके परेण नमास्मानम् तन्मगम् कृधि वीरुर्वदीयो रातीरपद्वेषाम् स्याक्रोधे वृक्षं यद्गावः परिषस्व जानान स्फुरं शरमर्चन्द्रियुभम् शरोमस्मद्यावयधिद्युमिन्द्र यथाद्याञ्जा पृथिवीञ्चान्द्रस्तिष्ठादितेजानम् एवारोगम् श्रावञ्चान्तस्तिष्ठतु मुञ्जयित् विद्मा शरस्यापितरम् पर्जन्यम् शतवृष्ण्यम् तेनार्ये तन्वे शकारम् पृथिव्यान्ते निषेजानम् बहिष्टे अस्तु बालिते विद्मा शरस्यापितरम् मित्रम् शतवृष्ण्यम् तेनार्ये तन्वे पृथिव्यान्ते निषेचानम् बहिष्टे अस्तु बालिति विद्मा शरस्यापितरम् वरुणम् शतवृष्ण्यम् तेनाये तन्वे शृङ्गारम् पृथिव्यान्ते निषेचानम् बहिष्टे अस्तु बालिति विद्मा शरस्यापितरम् चन्द्रम् शतवृष्ण्यम् तेनाते तन्वे शृङ्गारम् पृथिव्यान्ते निषेजानम् बहिष्टे अस्तु बालिति विद्मा शरस्यापितरम् सूर्यम् शतवृष्ण्यम् तेनाते तन्वे शृङ्गारम् पृथिव्यान्ते निषेजानम् बहिष्टे अस्तु बालिति यदान्द्रेषु गभीन्योर्यद्वस्तावधि संश्रोतम् एवा ते मोत्रम् उच्यताम् बहिर्बालिति सर्वगम् पृथिवेभिरद्मिमेहानम् वक्त्रम् सन्त्या एव
वाते मूत्रम् मुच्यताम् बहिर्बालिते सर्वकम् शीलन्ते वस्ते बिलं समुद्रस्यो दधेरिवा वाते मूत्रम् बहिर्बालिते सर्वकम् शुला परापा तदवा सृष्टा धिधन्वानः एवा ते मूत्रम् मुच्यताम् बहिर्बालिते सर्वकम् अम्बयो यन्त्यध्वाभिर्जामयो अध्वर्यताम् पृञ्जतेर्मधो नापयाः अमूर्या सह तानो हिन्मन्त्रध्वरम् अपो देवीर्वह्वये यत्र गावः पिबन्दिनः सिन्धुभ्यः कर्त्वम् हलिः अप्स्वा अन्तरमृतामप्सुभेषजम् अपामुद प्रशस्तिभिरश्वाभवाथ भाजिनो गावो भवथ भाजिनी आपोष्ठामायो भुवस्ताना ऊर्जे दधातना महेरणा यक्षासे यो वश्यवता मोरसस्तस्या भाजयते हनाः शरीरेव मातराः तस्मारङ्गमाम भोजस्य क्षया यजन्वाथ आपो जनयाथा जनः ईशानावार्याणां क्षयम् देश्चर्षणीनाम् अपोयाचामि भेषजम् शर्णो देवेरभिष्टाय आपो भवन्तु वेतये शय्योरभिश्रावन्तु नः अप्सु मे सोमो अप्रवीदन्तर्विश्वानि भेषज अग्निम् च विश्वशम् भुवम् आपः पृणीत भेषजम् वरूथम् तन्वे मम ज्योच सूर्यम् दृशे शन्न आपो धन्मन्याश्चमो सन्त्वनोऽप्याः शर्णः कनेत्रिमा आपश्य भूया कुम्भाभृदा शिवानः सन्तु भाषिति स्तुवानमग्न आवाहयातु धानम् किमीलिनम् त्वम् हिरेव वन्दितो हन्ता तस्योर्बभूविधा आद्यस्य परमेष्ठिम् जाता वेदस्तनोऽशिन् अग्ने तौलस्य प्राशानयातु धनान् विलापया विलापन्तु यातु धनात्रिनो ये किमेदिनाः अथेतमग्नेनो हविरिन्दश्च प्रतिहर्यतम् अग्निः पूर्वारभताम् प्रेन्द्रो नुदतु बाहुमानु ब्रवीतु सर्वो यातुमानयमस्मीत्येत्या पश्यामदे वीर्यम् जातवेदः प्रणो ब्रूहि यातु धानान् रुजक्षः त्वया सर्वे परितप्ताः पुरस्तादायम् प्रब्रुमाणा उपेतम् आराभस्वजातवेदोऽस्मार्थाय यज्ञिषे
स्त्री पुमानकारिहसस्तो बतांजनाः अयं स्तो बानागामदिमं स्मप्रतिहर्यला बृहस्पते वशे अध्वाग्नी सोमा विविध्यतम् यातु धानस्य सोमपजहि प्रजानयस्वचा निस्तु बानस्यापातय परमक्ष्युतावारम् यत्रैषामग्नेजनीमानिवेत्थगुहा सतामत्रिणां जातवेदः आस्त्वं ब्रह्माणा वावृधानो जज्ञेषां शतदर्हामग्ने अस्मिन् वसुवसावोधारयन्त्रिन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या विश्वे च देवास्मिन् ज्योतिषि धारयन्तु अस्य देवाः प्रतिषिज्योतिरस्तु सूर्यो अग्निरुदवाहिरण्यम् स्मदधाधे भवन्तोत्तमं नागमधीलोहयेमम् येनेन्द्राय समभारः पयांस्युत्तमेन ब्रह्माणा जातवेदः तेन त्वमग्न इह वर्धयेमं सा जातानां श्रीष्य आधे येनम् ऐशान्यज्ञमुतवर्चो देहं राजस्पोषामुत चित्तान्यज्ञे सपत्नास्मदधारे भवन्तोत्तमं नागमधीरोहयेमम् अयं देवानामसूरो विराजदिवशाहि सत्यावरुणस्य राज्ञाः तस्परि ब्रह्माणा शाशादान उग्रस्य मन्यो मृदिमन्नायामि नमस्ते राजन् वरुणासुमन्यवे विश्वं व्यक्रनिजगेशि दृग्धम् सहस्रामन्यान् प्रसोवामि साकं शतं जीवाति शरदस्तमायम् यदुरक्थान्द्रोदं जिह्वयाजिनं बहु राज्ञस्त्वा सत्यधर्मणा मुञ्जामि वरुणादहम् मुञ्जामि त्वा वैश्वानरादर्मवान्माहतस्परी सजातानुग्रेहावादब्रह्मचापाचिकीहिनः शक्ते भूषन्नस्मिन् सूतावर्यमाहोता कृणोतु मेधाः शिश्राताम् नार्युतप्राजाता विपर्वाणि जिहताम् सूतवाहु चतस्रो दिवः प्रदिशश्चतस्रो भूम्या उता देवागर्भं समैरयन्तं योर्नुवन्तु सूतावे सुषाव्योर्नो दुभियोनिं हापयामसि श्रद्धया सुषणे त्वमहत्त्वं विष्कले सृजा नेवा मांसेन पिबासि नेवा मज्जस्वाहादम् अवैतपृश्निषेवालं शुने जरायवतवेव जरायुपद्यताम् विदेभिरग्निमेहानं वयोनिं विगवीनिके
मातरं च पुत्रं च मितो मारं जरायुना वा जरायुपत्यताम् यथा वातो यथा मनो यथा पतं विपक्षिणः एवात्तं दाशमास्य साकं जरायुना जरायु जरायुपत्यताम् जरायुजः प्राथमपुष्ट्यो वृषा वादप्रजास्तनयन् नेदि वृष्ट्या सर्वमृळादि तन्वाजुजोरुजन्य एकमोजस्त्रेधा बीजक्रमे अङ्गे अङ्गे शोचिषा शिश्रियाणं नामस्यन्द्रस्त्वा हविषा विधेम अङ्गान् सामङ्गान् हविषा विधेम यो अग्राभे पर्वास्याग्रभीता मुञ्जशीर्षक्याकाशयेनं परुष्परुराभिवेशा यो अस्य यो अभ्रजा वातजायश्च सुष्मो वनस्पतीं स च तां पर्वतांश्च शर्मे परस्मै गात्राय शमस्ववाराय मे शर्मे चतुर्भ्यो अङ्गेभ्यश्चमस्तु तन्वे मम नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते अस्वश्नाने येनाशे अस्यासि नमस्ते प्रवतो न पात्यतस्तपः समूहासि मृडयानस्तनोभ्यमयस्तोकेभ्यस्कृधि प्रवादो न पान्नम एवास्तु तुभ्यं नमस्ते हेतये तपोषे जगृण्मः विद्मते धाम परमं गुहा यत्सामुद्रे अन्तर्निहितासि नाभिः यान् त्वा एवासुरन्ध विश्वदिशुं गृह्णाना सानाय धृष्णुम् सानो मृडविदधे गृह्णानादस्ये ते नमो अस्तु देवी भगामस्यावर्चादिश्यधि वृक्षादिवसजम् महाबुद्धैव पर्वादोज्योत्पितृष्वास्ताम् एषा ते राजन् कन्या वधूर्निधूयतां यमा सा मा दुर्बध्यतां गृहेऽथो भ्रातुरथो पितुः एषा ते गुरुपारामूते परिदध्वसि ज्योपितृष्वा आशीर्ष्णः समोऽप्यात् असीतस्य ते ब्रह्मणा कश्यपस्य गयस्य च अन्धकोशमेव चामयोऽपि नश्यामि ते भगम् संसंसावन्तृसिन्धावः संवादाः संवादत्रिणाः इमं यज्ञं प्रदिवो मे तु सन्तां संसाव्येण हविषाजुहोमि इहैव हवमायारमयः संश्रावणा उदेमं वर्धयता गिरः इहैव सर्वो यः पशुरस्मिन् तिष्ठ दुरारयिः ये नदीनां संसभन्त्युत्सा सदमक्षीताः तेभिर्मे सर्वैः संस्रावैर्धनं संस्रावयामसि ये सर्पिषः संस्रवन्ति
क्षीरस्याचोदकस्याचा सर्वै संस्रावैर्धनं संस्रावयामसि अग्निस्तुरीयो यातु हासो अस्मभ्यमधि प्रवदु सीसायाज्ञरूपावती सीसं महिन्द्रः प्रायच्छत्त रङ्गया तु चातानम् इदं विश्वं धंसात इदं वादके अत्रिणः अनेन विश्वाससहेया जातानि पिशाच्याः यदि नोगां हंसे अत्यश्वं यदि पुरुषम् तदन्त्वाशीषेन विद्यामो यथा नो सो अमीरः अमूर्यायन्ते योषितो हिरा लोहितवाससः अभ्रातार इव जामयस्तिष्ठन् गृहदवर्चसः तिष्ठावरे तिष्ठापर उदत्वं तिष्ठमध्यमे कनिष्ठिका च तिष्ठादिष्ठादिधमनिर्महीम् शतस्याधमनीनां सहस्रस्य हिराणाम् अस्थुलिन्मध्यमा इमाः सागमन्तारंसता परे पस्सिका पावते बृहत्यक्रमीण तिष्ठाते लयाता सुखम् निर्लक्ष्म्यम् राम्याम् सुवामसि अथ या भद्रा दानेन प्रजायाम् नयामसि निरलाणिं सविदासाविरक्पदोर्निरस्तायोर्वरुण मित्रो अर्यमा निरस्मभ्यमनो मतिरराणा प्रेमां देवा आसामिषः सौभागाय यत्ता आत्मनि तन्वां घोरमस्ति यद्वा केशे सुप्रतिलक्षाणेव सर्वं दत्वा चापहन्म वयं देवस्त्वा सविता सूदयतु ऋष्यापदीं मृषादतीं दोषेधां विधमामुता विलीढ्यं राम्यामसि मानो विदन् व्याधिनो महाभिव्याधिनो विदन् आराच्छारव्या अस्मद्विषु चीरिन्द्रपादय विश्वं च अस्मत्सरावपदन्तो ये अस्ता ये चास्याः दैवीर्मनुष्ये च भो मम मित्रान् विविध्यत यो नस्वो यो अराणः स जात उत निष्ठ्यो यो अस्माभिता सति रुद्रश्चारव्या एतान् महामित्रान् विविध्यतु यः सपत्नो यो सापत्नो यश्च द्विषञ्छपारिणः देवास्तं सर्वे धूर्वन्धो ब्रह्मवर्म ममान्तारम् भवतु देवसो मास्मिन् यज्ञे मारुतो मृडतानः मानो विदतभिभामो अशस्तिर्मानो विदत्वजिना द्वेष्याय
ధ్యాయముగశ్చయద్వధంవారుణయావయామాధం మహాస్మిత్రసాహో అస్తృత నయస్యాహన్యతే సఖా నీయతే స్వస్తిదా విషాంబదుర్వృత్రీమృధో వశీ వృషేంద్ర పురేతున సోమపాభయంకర ఇంద్రమృధోచ్చృత్యత అథవంగామయాతమోయో అస్మాభిదాసాది విరక్షో విమృధో విమృత్రహనోరుద విమన్యమింద్రవృత్రహన్న మిత్రస్యాభిదాస అపేంద్రద్విషతో మనోపజిజ్యా సతో మఘం విమహచ్ఛర్మా యచ్ఛవరీయో యావయావధం అనుసూర్యముదాయతాం మృత్యోతో హరిమాచాతే గోరోహీతస్య వర్ణేన తేన త్వా పరిదధ్వసి రోహిణైర్వర్ణైర్దీర్ఘాయుత్పాయాదధ్వసిమారపాసోహారితో భువాతు యా రోహిణీర్దేవత్యా గోయా ఉత రోహిణీ రూపం రూపం ధ్వసి హరిమాణం రోపణకాసు దధ్వసి అథో హరిద్రవేషు మే హరిమాణం దిదధ్వసి నగతం జాతాస్యోషధేరా మే కృష్ణే అసిక్ని చ ఇదం రాజ నిరజయం ఫలితం జయతు కైలాసం చ ఫలితం చ నిరితో నాశయా పృషాతు ఆత్మా స్వవేజతాం వర్ణః పరా శుక్లాని పాతయ అసీతం తే ప్రళయానమాస్థానమసీతం తవ అసిగ్నిశోషధే నిరితో నాశయా పృషాదు అసిరిదస్యాఖిలాసస్య తనోజస్యాచయ త్వచీ దూష్యాకృతస్య బ్రహ్మాణాలక్ష్మశ్వేతమానీనశం స్వపర్ణా జాతః ప్రథమస్తస్య త్వం విత్తమాసిథ తదాసురీయుధాజితారూపం చక్రే వనస్పతి ఆసురీచక్రే ప్రథమేదం కైలాస భేషజమిదం కైలాసనాశానం అనేన షట్కైలాసం స్వరూపమకరత్వజం స్వరూపానామాతే మాతా స్వరూపానామాతే పితా స్వరూపగత్వమాషధే సా స్వరూపమిదం క్రోధి శ్యామా స్వరూపం కరాణి పృథివ్యా అధ్యభూతా ఇదమోష ప్రజాలయ పునా రూపాణి కల్పయా కళ్యాణ నిధయే